ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याम् एकविंशः पाठः। एकविंशः अकारान्तः पुल्लिङ्गः एकविंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनम्। एकविंशः विशेषणं पाठः विशेष्यः। एकश्च विंशतिश्च एकविंशतिः एकविंशतेः पूर्णः एकविंशः। 21वां पाठ भ्रातृभगिन्योः संवादः। भ्रातृभगिन्योः ईकारान्तः स्त्रीलिङ्गः भ्रातृभगिनी शब्दः षष्ठी विभक्तिः द्विवचनं। संवादः अकारान्तः पुल्लिङ्गः संवादशब्दः प्रथमा विभक्तिः एकवचनं। भ्राता च भगिनी च भ्रातृभगिन्यौ तयोः भ्रातृभगिन्योः। भाई बहन का संवाद। भ्राता अयि आर्ये श्रान्तः अस्मि अहं पठनेन। अयि अव्ययः आर्ये आकारान्तः स्त्रीलिङ्गः आर्या शब्दः संबोधन प्रथमा विभक्तिः एकवचनं। श्रान्तः अकारान्तः पुल्लिङ्गः श्रान्तशब्दः प्रथमा विभक्तिः एकवचनम्। अस्मि असभुवि धातुः लट्लकार उत्तमपुरुषः एकवचनम्। अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं। पठनेन अकारान्तः नपुंसकलिङ्ग पठनशब्दः तृतीया विभक्तिः एकवचनम्। हे आर्ये मैं पढ़ने से थका हुआ हूँ। अधुना क्रीडावः कञ्चित् कालम्। अधुना अव्ययः क्रीडावः। क्रीडृविहरणे धातुः लट्लकार उत्तमपुरुषः एकवचनं लट्लकार उत्तमपुरुषः द्विवचनं। कञ्चित् अव्ययः कालम् अकारान्तः पुल्लिङ्गः कालशब्दः द्वितीया विभक्तिः एकवचनम्। अब कुछ समय खेलते हैं। भगिनी तेन ही आगच्छ वत्स। तेन सर्वनाम नपुंसकलिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं। हि अव्ययः आगच्छ आङ्पूर्वक गम्लरि गतौ धातुः लोट्लकार मध्यमपुरुषः एकवचनं। वत्स अकारान्तः पुल्लिङ्गः वत्सशब्दः संबोधन प्रथमा विभक्तिः एकवचनं। हे वत्स तो आओ। अत्र उद्याने इतस्ततः स्वैरं विहरावः। अत्र अव्ययः उद्याने अकारान्तः नपुंसकलिङ्ग उद्यानशब्दः सप्तमी विभक्तिः एकवचनम्। इतस्ततः अव्ययः स्वैरम् अकारान्तः नपुंसकलिङ्ग स्वैरशब्दः प्रथमा विभक्तिः एकवचनं। विहरावः विपूर्वक ह्री हरणे धातुः लट्लकार उत्तमपुरुषः द्विवचनम्। यहाँ उद्यान में इधर उधर स्वच्छंद घूमते हैं। भ्राता साधु उक्तं भवत्या। साधु उकारान्तः नपुंसकलिङ्ग साधु शब्दः प्रथमा विभक्तिः एकवचनम्। उक्तम् अकारान्तः नपुंसकलिङ्ग उक्तशब्दः प्रथमा विभक्तिः एकवचनं। भवत्या ईकारान्तः स्त्रीलिङ्गः भवती शब्दः तृतीया विभक्तिः एकवचनम्। आपके द्वारा ठीक कहा गया। तदेव शीतलं स्थलं गच्छावः। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनम्। एव अव्ययः शीतलम् अकारान्तः नपुंसकलिङ्ग शीतलशब्दः द्वितीया विभक्तिः एकवचनं। स्थलम् अकारान्तः नपुंसकलिङ्ग स्थलशब्दः द्वितीया विभक्तिः एकवचनं। गच्छावः गम्लरि गतौ धातुः लट्लकार उत्तमपुरुषः द्विवचनं। तत् शीतलं विशेषणे स्थलं विशेष्यः। स्थल्यते स्थीयते अत्र इति स्थलम्। उसी शीतल स्थल को चलते हैं। भगिनी वत्स पश्य एतानि सुगन्धीनि जपापुष्पाणि। वत्स अकारान्तः पुल्लिङ्गः वत्सशब्दः संबोधन प्रथमा विभक्तिः एकवचनं। पश्य दृशिर्प्रेक्षणे धातुः लोट्लकार मध्यमपुरुषः एकवचनम्। एतानि सर्वनाम नपुंसकलिङ्ग एतत् शब्दः द्वितीया विभक्तिः बहुवचनं। सुगन्धीनि इकारान्तः नपुंसकलिङ्ग सुगन्धिशब्दः द्वितीया विभक्तिः बहुवचनं। जपापुष्पाणि अकारान्तः नपुंसकलिङ्ग जपापुष्पशब्दः द्वितीया विभक्तिः बहुवचनम्। एतानि सुगन्धीनि विशेषणे जपापुष्पाणि विशेष्यः।
सुष्ठु गंधम यस्य तत् सुगंधि तानि सुगंधीनि। जपा च तत्पुष्पम च जपा पुष्पम तानि जपा पुष्पानि। हे वत्स, इन सुगंधित जपा कुसुमों को देखो। भ्राता, अहो विविधाः मनोहराः च एतेषां वर्णाः। अहो अव्ययः विविधाः, अकारान्तः पुल्लिङ्गः विविध शब्दः, प्रथमा विभक्तिः बहुवचनं। मनोहराः अकारान्तः पुल्लिङ्गः मनोहर शब्दः, प्रथमा विभक्तिः बहुवचनं। च अव्ययः एतेषां सर्वनाम नपुंसकलिंग एतत् शब्दः, षष्ठी विभक्तिः बहुवचनं। वर्णाः अकारान्तः पुल्लिङ्गः वर्णशब्दः, प्रथमा विभक्तिः बहुवचनं। विविधाः मनोहराः विशेषणे, वर्णाः विशेष्यः। मनोहरतीति मनोहरः, ते मनोहराः। ओहो, इनके अलग अलग प्रकार के सुंदर रंग हैं। द्वे पुष्पे अहम लुनामि। द्वे संख्यावाची द्वि शब्दः, द्वितीया विभक्तिः द्विवचनं। पुष्पे अकारान्तः नपुंसकलिंग पुष्प शब्दः, द्वितीया विभक्तिः द्विवचनम्। अहम सर्वनाम अस्मत् शब्दः, प्रथमा विभक्तिः एकवचनं। लुनामि लुई छेदने धातुः, लट् लकार उत्तम पुरुषः एकवचनं। द्वे विशेषणं पुष्पे विशेष्यः। मैं दो फूलों को तोड़ता हूँ। एकं तुभ्यं दास्यामि, अन्यच्च भविष्यति मदर्थम। एकं संख्यावाची एक शब्दः, द्वितीया विभक्तिः एकवचनं। तुभ्यं सर्वनाम युष्मत् शब्दः, चतुर्थी विभक्तिः एकवचनं। दास्यामि डुदाय दाने धातुः, लृट् लकार उत्तम पुरुषः एकवचनं। अन्यत् सर्वनाम नपुंसकलिंग अन्यत् शब्दः, प्रथमा विभक्तिः एकवचनं। च अव्ययः भविष्यति भूसत्तायां धातुः, लट् लकार प्रथम पुरुषः एकवचनं। मदर्थम अकारान्तः नपुंसकलिंग मदर्थ शब्दः, प्रथमा विभक्तिः एकवचनं। एक तुम्हें देता हूं, एक तुम्हें दूंगा और दूसरा मेरे लिए होगा। कह नु वर्णः रोचते तुभ्यं। कह सर्वनाम पुल्लिंग किम शब्दः, प्रथमा विभक्तिः एकवचनं। नु अव्ययः वर्णः अकारान्तः पुल्लिंगः वर्णशब्दः, प्रथमा विभक्तिः एकवचनं। रोचते रुचदीप्ता वभिप्रीतौ च धातुः, लट् लकार प्रथम पुरुषः एकवचनं। तुभ्यं सर्वनाम युष्मत् शब्दः, सर्वनाम युष्मत् शब्दः, चतुर्थी विभक्तिः एकवचनं। तुम्हें कौन सा वर्ण अच्छा लगता है? भगिनी न एतद् युक्तं। न अव्ययः एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः, प्रथमा विभक्तिः एकवचनं। युक्तम् अकारान्तः नपुंसकलिंग युक्त शब्दः, प्रथमा विभक्तिः एकवचनं। एतत् विशेषणं युक्तं विशेष्यः। यह युक्त नहीं। वत्स मा एवं कुरु। वत्स अकारान्तः पुल्लिंगः वत्स शब्दः, संबोधन प्रथमा विभक्तिः एकवचनं। मा अव्ययः एवं अव्ययः। कुरु डुक्रिय करणे धातुः, लोट् लकार मध्यम पुरुषः एकवचनं। हे वत्स, ऐसे मत करो। पुष्पाणां दर्शनेन सुगंधेन च प्रीता अस्मि। पुष्पाणाम् अकारान्तः नपुंसकलिंग पुष्प शब्दः, षष्ठी विभक्तिः बहुवचनं। दर्शनेन अकारान्तः नपुंसकलिंग दर्शन शब्दः, तृतीया विभक्तिः एकवचनं। सुगंधेन अकारान्तः पुल्लिंगः सुगंध शब्दः, तृतीया विभक्तिः एकवचनं। च अव्ययः प्रीता आकारान्तः स्त्रीलिंगः प्रीता शब्दः, प्रथमा विभक्तिः एकवचनं। अस्मि असभुवि धातुः, लट् लकार उत्तम पुरुषः एकवचनं। फूलों के देखने से और सुगंध से प्रसन्न हूँ। ईश्वरस्य पूजनार्थम एतानि पुष्पाणि श्वः प्रभाते लुनीवः। ईश्वरस्य अकारान्तः पुल्लिंगः ईश्वर शब्दः, षष्ठी विभक्तिः एकवचनं। पूजनार्थम अव्ययः एतानि सर्वनाम नपुंसकलिंग एतत् शब्दः, द्वितीया विभक्तिः बहुवचनं। पुष्पाणि अकारान्तः नपुंसकलिंग पुष्प शब्दः,
द्वितीया विभक्तिः बहुवचनं, श्वः अव्ययः, प्रभाते अकारान्तः पुल्लिङ्गः प्रभातशब्दः, सप्तमी विभक्तिः एकवचनं, लुनीवः लुञ् छेदने धातुः, लट् लकार उत्तमपुरुषः द्विवचनम्। एतानि विशेषणं पुष्पाणि विशेष्यः। इन फूलों को ईश्वर की पूजा के लिए कल प्रातःकाल तोड़ते हैं। भ्राता किमर्थम न अधुना, किमर्थम अव्ययः, न अव्ययः, अधुना अव्ययः, अब क्यों नहीं। बहु रोचते खलु मह्यम एतद् आरक्तं जपा पुष्पम, बहु अव्ययः, रोचते रुचदीप्तावभिप्रीतौ च धातुः, लट् लकार प्रथमपुरुषः एकवचनं, खलु अव्ययः, मह्यम सर्वनाम अस्मत् शब्दः चतुर्थी विभक्तिः एकवचनम्, एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम्, आरक्तम् अकारान्तः नपुंसकलिंग आरक्त शब्दः प्रथमा विभक्तिः एकवचनं, जपा पुष्पम् अकारान्तः नपुंसकलिंग जपा पुष्प शब्दः प्रथमा विभक्तिः एकवचनम्। एतत् आरक्तं विशेषणे, जपा पुष्पं विशेष्यः। ईषद् रक्तम् आरक्तम्, जपा च तत्पुष्पं च, जपा पुष्पम्। मुझे यह लाल जपा कुसुम बहुत अच्छा लगता है। भगिनी अपि न स्मरसि यत् पितृचरणाः अस्मान् प्रतिदिनम् उपदिशन्ति, अपि अव्ययः, न अव्ययः, स्मरसि स्मृ आध्याने धातुः, लट् लकार मध्यमपुरुषः एकवचनं, यत् अव्ययः, पितृचरणाः अकारान्तः पुल्लिङ्गः पितृचरणशब्दः प्रथमा विभक्तिः बहुवचनम्, अस्मान् सर्वनाम अस्मत् शब्दः द्वितीया विभक्तिः बहुवचनं, प्रतिदिनम् अव्ययः, उपदिशन्ति उपपूर्वक दिश अतिसर्जने धातुः, लट् लकार प्रथमपुरुषः बहुवचनम्। क्या स्मरण नहीं करते हो कि पिताजी हमें प्रतिदिन उपदेश करते हैं। भ्राता किमिति, क्या, कः नाम तस्य अत्र संबंधः, कः सर्वनाम पुल्लिंग, किम शब्दः प्रथमा विभक्तिः एकवचनं, नाम नकारान्तः नपुंसकलिंग नामन शब्दः प्रथमा विभक्तिः एकवचनं, तस्य सर्वनाम पुल्लिंग तत् शब्दः षष्ठी विभक्तिः एकवचनं, तस्य सर्वनाम नपुंसकलिंग तत् शब्दः षष्ठी विभक्तिः एकवचनम्, अत्र अव्ययः संबंधः अकारान्तः पुल्लिंगः संबंध शब्दः प्रथमा विभक्तिः एकवचनम्। उसका यहाँ क्या संबंध है। भगिनी सर्वाणि वस्तूनि प्रथमम् ईश्वराय अर्पय। सर्वाणि सर्वनाम नपुंसकलिंग सर्वशब्दः द्वितीया विभक्तिः बहुवचनं, वस्तूनि उकारान्तः नपुंसकलिंग वस्तुशब्दः द्वितीया विभक्तिः बहुवचनं, प्रथमम् अव्ययः ईश्वराय अकारान्तः पुल्लिंगः ईश्वरशब्दः चतुर्थी विभक्तिः एकवचनम्, अर्पय अर्पि धातुः लोट् लकार मध्यमपुरुषः एकवचनम्। सर्वाणि विशेषणं वस्तूनि विशेष्यः। पहले सब वस्तुओं को ईश्वर को अर्पित करो। अनंतरम तानि त्वं सुखेन सेवस्व इति। अनंतरम अव्ययः, तानि सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः बहुवचनं, त्वं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः एकवचनं, सुखेन अकारान्तः नपुंसकलिंग सुख शब्दः तृतीया विभक्तिः एकवचनं, सेवस्व शेवरि सेवने धातुः लोट् लकार मध्यमपुरुषः एकवचनम् इति अव्ययः। न विद्यते अंतरम यस्य तत् अनंतरम। बाद में तुम उनको सुखपूर्वक सेवन करो ऐसा। भ्राता दिष्ट्या सम्यक् बोधितः अस्मि अहं भवत्या। दिष्ट्या इकारान्तः स्त्रीलिंगः दिष्टिशब्दः तृतीया विभक्तिः एकवचनं, सम्यक् अव्ययः, बोधितः अकारान्तः पुल्लिंगः बोधितशब्दः प्रथमा विभक्तिः एकवचनं, अस्मि असभुवि धातुः लट् लकार उत्तमपुरुषः एकवचनं, अहं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः एकवचनं, भवत्या ईकारान्तः स्त्रीलिंगः भवती शब्दः तृतीया विभक्तिः एकवचनं।
सौभाग्य से मैं आपके द्वारा ठीक समझाया गया हूँ। नाहम अधुना एकमपि पुष्पं प्रथमं गृह्णामि न अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् अधुना अव्ययः एकं संख्यावाची एकशब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः पुष्पम् अकारान्तः नपुंसकलिंग पुष्पशब्दः द्वितीया विभक्तिः एकवचनं प्रथमम् अव्ययः गृह्णामि ग्रह उपादाने धातुः लट् लकार उत्तमपुरुषः एकवचनम् एकं विशेषणं पुष्पं विशेष्यः। मैं अब पहले एक भी फूल को नहीं लेता हूँ। भगिनी एवं एतत् एवं अव्ययः एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम्। ऐसा ही एषः एव सदाचारः एषः सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः सदाचारः अकारान्तः पुल्लिंगः सदाचार शब्दः प्रथमा विभक्तिः एकवचनम् एषः विशेषणं सदाचारः विशेष्यः। यह ही सदाचार। पश्य तस्मिन् आम्रवृक्षे कूजन्ति बहवः खगाः। पश्य दृशिर् प्रेक्षणे धातुः लोट् लकार मध्यमपुरुषः एकवचनं तस्मिन् सर्वनाम पुल्लिंग तत् शब्दः सप्तमी विभक्तिः एकवचनम् आम्रवृक्षे अकारान्तः पुल्लिंगः आम्रवृक्ष शब्दः सप्तमी विभक्तिः एकवचनं कूजन्ति कूज अव्यक्ते शब्दे धातुः लट् लकार प्रथमपुरुषः बहुवचनं बहवः सर्वनाम बहुशब्दः सर्वनाम पुल्लिंग बहुशब्दः प्रथमा विभक्तिः बहुवचनं खगाः अकारान्तः पुल्लिंगः खगशब्दः प्रथमा विभक्तिः बहुवचनं तस्मिन् विशेषणम् आम्रवृक्षे विशेष्यः बहवः विशेषणं खगाः विशेष्यः। आम्रस्य वृक्षः आम्रवृक्षः तस्मिन् आम्रवृक्षे। देखो उस आम्रवृक्ष पर बहुत सारे पक्षी कूजते हैं। भगिनी एवं एतत् एवं अव्ययः एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम्। ऐसा ही एषः एव सदाचारः एषः सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः सदाचारः अकारान्तः पुल्लिंगः सदाचार शब्दः प्रथमा विभक्तिः एकवचनम् एषः विशेषणं सदाचारः विशेष्यः। यह ही सदाचार। पश्य तस्मिन् आम्रवृक्षे कूजन्ति बहवः खगाः। पश्य दृशिर् प्रेक्षणे धातुः लोट् लकार मध्यमपुरुषः एकवचनं तस्मिन् सर्वनाम पुल्लिंग तत् शब्दः सप्तमी विभक्तिः एकवचनम् आम्रवृक्षे अकारान्तः पुल्लिंगः आम्रवृक्ष शब्दः सप्तमी विभक्तिः एकवचनं कूजन्ति कूज अव्यक्ते शब्दे धातुः लट् लकार प्रथमपुरुषः बहुवचनं बहवः सर्वनाम बहुशब्दः सर्वनाम पुल्लिंग बहुशब्दः प्रथमा विभक्तिः बहुवचनं खगाः अकारान्तः पुल्लिंगः खगशब्दः प्रथमा विभक्तिः बहुवचनं तस्मिन् विशेषणम् आम्रवृक्षे विशेष्यः बहवः विशेषणं खगाः विशेष्यः। आम्रस्य वृक्षः आम्रवृक्षः तस्मिन् आम्रवृक्षे। देखो उस आम्रवृक्ष पर बहुत सारे पक्षी कूजते हैं। भ्राता अहो कलकलः खगानाम् अहो अव्ययः कलकलः अकारान्तः पुल्लिंगः कलकल शब्दः प्रथमा विभक्तिः एकवचनं खगानाम् अकारान्तः पुल्लिंगः खगशब्दः षष्ठी विभक्तिः बहुवचनं। ओहो पक्षियों का कलकल। किमर्थं नु ते एतादृशं रवं कुर्वन्ति किमर्थम् अव्ययः नु भ्राता अहो कलकलः खगानाम् अहो अव्ययः कलकलः अकारान्तः पुल्लिंगः कलकल शब्दः प्रथमा विभक्तिः एकवचनं खगानाम् अकारान्तः पुल्लिंगः खगशब्दः षष्ठी विभक्तिः बहुवचनं। ओहो पक्षियों का कलकल। किमर्थं नु ते एतादृशं रवं कुर्वन्ति किमर्थम् अव्ययः नु अव्ययः ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं एतादृशम् अकारान्तः पुल्लिंगः एतादृश शब्दः द्वितीया विभक्तिः एकवचनं रवम् अकारान्तः पुल्लिंगः रवशब्दः द्वितीया विभक्तिः एकवचनं कुर्वन्ति डुक्रिय करणे धातुः लट् लकार प्रथमपुरुषः बहुवचनम् एतादृशं विशेषणं रवं विशेष्यः। किस लिए वे इस प्रकार शब्द कर रहे हैं। भगिनी एषः संध्याकालः वर्तते
एषः सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। सन्ध्याकालः अकारान्तः पुल्लिङ्गः सन्ध्याकालशब्दः प्रथमा विभक्तिः एकवचनं। वर्तते वृत्तुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनम्। एषः विशेषणं सन्ध्याकालः विशेष्यः। सन्ध्यायाः कालः सन्ध्याकालः। यः सन्ध्याकाले खगाः अस्मिन् समये गृहम् आगच्छन्ति। खगाः अकारान्तः पुल्लिङ्गः खगशब्दः प्रथमा विभक्तिः बहुवचनम्। अस्मिन् सर्वनाम पुल्लिङ्ग इदं शब्दः सप्तमी विभक्तिः एकवचनं। समये अकारान्तः पुल्लिङ्गः समयशब्दः सप्तमी विभक्तिः एकवचनं। गृहम् अकारान्तः नपुंसकलिङ्ग गृहशब्दः द्वितीया विभक्तिः एकवचनम्। आगच्छन्ति आङ् पूर्वक गम्लरि गतौ धातुः लट् लकार प्रथमपुरुषः बहुवचनम्। अस्मिन् विशेषणं समये विशेष्यः। पक्षी इस समय घर आते हैं। तान् दृष्ट्वा तेषाम् अपत्यानि सहसा एव कुर्वन्ति कलकलं। तान् सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः बहुवचनं। दृष्ट्वा अव्ययः। तेषां सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः बहुवचनम्। अपत्यानि अकारान्तः नपुंसकलिङ्ग अपत्य शब्दः प्रथमा विभक्तिः एकवचनं प्रथमा विभक्तिः बहुवचनं। सहसा अव्ययः एव अव्ययः। कुर्वन्ति डुक्रिय करणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं। कलकलम अकारान्तः पुल्लिङ्गः कलकल शब्दः द्वितीया विभक्तिः एकवचनम्। उनको देखकर उनके बच्चे अकस्मात ही कलकल ध्वनि करते हैं। तत्रैव तावत् गच्छावः। तत्र अव्ययः एव अव्ययः तावत् अव्ययः गच्छावः। गम्लरि गतौ धातुः लट् लकार उत्तम पुरुषः द्विवचनम्। तो वहीं चलते हैं। भ्राता किमानयन्ति ननु खगाः गृहं। किम सर्वनाम नपुंसकलिङ्ग किम शब्दः द्वितीया विभक्तिः एकवचनम्। आनयन्ति आङ् पूर्वक ऋणीय प्रापणे धातुः लट् लकार प्रथमपुरुषः बहुवचनं। ननु अव्ययः। खगाः अकारान्तः पुल्लिङ्गः खगशब्दः प्रथमा विभक्तिः बहुवचनं। गृहम् अकारान्तः नपुंसकलिङ्ग गृहशब्दः द्वितीया विभक्तिः एकवचनम्। पक्षी घर को क्या लाते हैं। भगिनी किमपि खाद्यं। किम सर्वनाम नपुंसकलिङ्ग किम शब्दः द्वितीया विभक्तिः एकवचनम्। अपि अव्ययः। खाद्यम् अकारान्तः नपुंसकलिङ्ग खाद्यशब्दः द्वितीया विभक्तिः एकवचनम्। किम विशेषणं खाद्यं विशेष्यः। किसी खाद्य पदार्थ को धान्यकणान् कीटकान् वा। धान्यकणान् अकारान्तः पुल्लिङ्गः धान्यकणशब्दः द्वितीया विभक्तिः बहुवचनं। कीटकान् अकारान्तः नपुंसकलिङ्ग कीटकशब्दः द्वितीया विभक्तिः बहुवचनं। धान्यानां कणः धान्यकणः। तान् धान्यकणान् धान के कणों को अथवा कीड़ों को। भ्राता कस्मै प्रयच्छन्ति ते तत् खाद्यं। कस्मै सर्वनाम पुल्लिङ्ग किम शब्दः चतुर्थी विभक्तिः एकवचनं। प्रयच्छन्ति प्रपूर्वक दाण दाने धातुः लट् लकार प्रथमपुरुषः बहुवचनं। ते सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनं। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं। खाद्यम् अकारान्तः नपुंसकलिङ्ग खाद्यशब्दः द्वितीया विभक्तिः एकवचनं। वे उस खाद्य पदार्थ को किसको देते हैं। भगिनी नूनम आत्मनः अपत्येभ्यः। नूनम अव्ययः। आत्मनः नकारान्तः पुल्लिङ्गः आत्मन शब्दः षष्ठी विभक्तिः एकवचनम्। अपत्येभ्यः अकारान्तः नपुंसकलिङ्ग अपत्य शब्दः चतुर्थी विभक्तिः बहुवचनम्। निश्चय से अपने बच्चों को। पश्य अस्यां शाखायाम् एतद् कपोत्याः नीडम्। पश्य दृशिर्प्रेक्षणे धातुः लोट् लकार मध्यमपुरुषः एकवचनम्। अस्यां सर्वनाम स्त्रीलिङ्ग इदं शब्दः सप्तमी विभक्तिः एकवचनं। शाखायाम् आकारान्तः स्त्रीलिङ्गः शाखा शब्दः सप्तमी विभक्तिः एकवचनम्। एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः द्वितीया विभक्तिः एकवचनं। कपोत्याः ईकारान्तः स्त्रीलिङ्गः कपोती शब्दः षष्ठी विभक्तिः एकवचनं। नीडम् अकारान्तः नपुंसकलिङ्ग नीडशब्दः
द्वितीया विभक्तिः एकवचनम्। एतद् विशेषणं नीडं विशेष्यः। अस्यां विशेषणं शाखायां विशेष्यः। देखो इस शाखा पर इस कबूतरी के घोंसले को। भ्राता अहो रुचिरमेतन्नीडम्। अहो अव्ययः रुचिरम् अकारान्तः नपुंसकलिंग रुचिर शब्दः प्रथमा विभक्तिः एकवचनम्। एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम्। नीडम् अकारान्तः नपुंसकलिंग नीड शब्दः प्रथमा विभक्तिः एकवचनम्। ओहो यह घोंसला सुंदर है। किम करोति एषा कपोति। किम सर्वनाम नपुंसकलिंग किम शब्दः द्वितीया विभक्तिः एकवचनम्। करोति डुक्रिय करणे धातुः लट् लकार प्रथम पुरुषः एकवचनम्। एषा सर्वनाम स्त्रीलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। कपोति ईकारान्तः स्त्रीलिंगः कपोति शब्दः प्रथमा विभक्तिः एकवचनम्। एषा विशेषणं कपोति विशेष्यः। यह कबूतरी क्या करती है। भगिनी इयम् आत्मनः अपत्येभ्यः धान्यकणान् यच्छति। इयं सर्वनाम स्त्रीलिंग इदं शब्दः प्रथमा विभक्तिः एकवचनम्। आत्मनः नकारान्तः पुल्लिंगः आत्मन शब्दः षष्ठी विभक्तिः एकवचनम्। अपत्येभ्यः अकारान्तः नपुंसकलिंग अपत्य शब्दः चतुर्थी विभक्तिः बहुवचनम्। धान्यकणान् अकारान्तः पुल्लिंगः धान्यकण शब्दः द्वितीया विभक्तिः बहुवचनं। यच्छति दान दाने धातुः लट् लकार प्रथम पुरुषः एकवचनम्। यह अपने बच्चों को धान्य कणों को देती है। इयं खलु तेषां माता। इयं सर्वनाम स्त्रीलिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं। खलु अव्ययः तेषां सर्वनाम पुल्लिंग तत् शब्दः षष्ठी विभक्तिः बहुवचनं। माता ऋकारान्तः स्त्रीलिंगः मातृशब्दः प्रथमा विभक्तिः एकवचनम्। इयं विशेषणं माता विशेष्यः। यह उनकी माता है। यथा आवयोः अम्बा आवाभ्याम् अन्नं प्रयच्छति तथैव करोति इयम्। यथा अव्ययः आवयोः सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः द्विवचनम्। अम्बा आकारान्तः स्त्रीलिंगः अम्बा शब्दः प्रथमा विभक्तिः एकवचनम्। आवाभ्यां सर्वनाम अस्मत् शब्दः चतुर्थी विभक्तिः द्विवचनम्। अन्नम् अकारान्तः नपुंसकलिंग अन्न शब्दः द्वितीया विभक्तिः एकवचनं। प्रयच्छति प्रपूर्वक दान दाने धातुः लट् लकार प्रथम पुरुषः एकवचनम्। तथा अव्ययः एव अव्ययः करोति डुक्रिय करणे धातुः लट् लकार प्रथम पुरुषः एकवचनम्। इयं सर्वनाम स्त्रीलिंग इदं शब्दः प्रथमा विभक्तिः एकवचनम्। जैसे हम दोनों की माता हम दोनों को अन्न देती है वैसे ही यह करती है। भ्राता अहो वात्सल्यं कपोत्याः स्वेषु अपत्येषु। अहो अव्ययः वात्सल्यम् अकारान्तः नपुंसकलिंग वात्सल्य शब्दः प्रथमा विभक्तिः एकवचनं। कपोत्याः ईकारान्तः स्त्रीलिंगः कपोती शब्दः षष्ठी विभक्तिः एकवचनं। स्वेषु अकारान्तः नपुंसकलिंग स्वशब्दः सप्तमी विभक्तिः बहुवचनम्। अपत्येषु अकारान्तः नपुंसकलिंग अपत्य शब्दः सप्तमी विभक्तिः बहुवचनम्। स्वेषु विशेषणम् अपत्येषु विशेष्यः। वत्सलस्य भावः कर्म वा वात्सल्यम्। ओहो कबूतरी का अपने बच्चों पर प्रेम। अथ कीदृशाः एते शावकाः। अथ अव्ययः कीदृशाः अकारान्तः पुल्लिंगः कीदृश शब्दः प्रथमा विभक्तिः बहुवचनम्। एते सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः बहुवचनं। शावकाः अकारान्तः पुल्लिंगः शावक शब्दः प्रथमा विभक्तिः बहुवचनं। कीदृशाः एते विशेषणे शावकाः विशेष्यः। ये बच्चे कैसे हैं। कीदृशं च एतन्नीडम्। कीदृशम् अकारान्तः नपुंसकलिंग कीदृश शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। नीडम् अकारान्तः नपुंसकलिंग नीड शब्दः प्रथमा विभक्तिः एकवचनं। कीदृशम् एतत् विशेषणे नीडं विशेष्यः। यह घोंसला कैसा है। द्रष्टुम इच्छामि तत्सर्वं। द्रष्टुम अव्ययः इच्छामि इषु इच्छायां धातुः लट् लकार उत्तम पुरुषः एकवचनं। तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं। सर्वं
सर्वनाम नपुंसकलिंग सर्वशब्दः द्वितीया विभक्तिः एकवचनम्। उस सब को देखना चाहता हूँ। अधुनैव अहं वृक्षम् आरोहामि नीडं च आनयामि। अधुना अव्ययः एव अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं वृक्षम्। अकारान्तः पुल्लिङ्गः वृक्षशब्दः द्वितीया विभक्तिः एकवचनम् आरोहामि। आङ्पूर्वगृहबीजजन्मनि प्रादुर्भावे च धातुः लट् लकार उत्तमपुरुषः एकवचनं नीडम्। अकारान्तः नपुंसकलिङ्ग नीडशब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः आनयामि। आङ्पूर्वकृणीय प्रापणे धातुः लट् लकार उत्तमपुरुषः एकवचनम्। अभी मैं वृक्ष चढ़ता हूँ और घोंसले को लाता हूँ। भगनी मा मा एवं मा अव्ययः मा अव्ययः एवं अव्ययः। नहीं नहीं ऐसे न एतद्युक्तं वत्स न अव्ययः एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं युक्तम्। अकारान्तः नपुंसकलिंग युक्तशब्दः प्रथमा विभक्तिः एकवचनं वत्स। अकारान्तः पुल्लिङ्गः वत्स शब्दः संबोधन प्रथमा विभक्तिः एकवचनं। हे वत्स यह युक्त नहीं। दूरतः एव त्वम् एतत् सर्वं पश्य। दूरतः अव्ययः एव अव्ययः त्वं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः एकवचनं एतत्। सर्वनाम नपुंसकलिंग एतत् शब्दः द्वितीया विभक्तिः एकवचनं सर्वं। सर्वनाम नपुंसकलिंग सर्वशब्दः द्वितीया विभक्तिः एकवचनं पश्य। दृश्यप्रेक्षणे धातुः लोट् लकार मध्यमपुरुषः एकवचनं। तुम इस सब को दूर से ही देखो। मा पीडय एतान् खगान्। मा अव्ययः पीडय। पीड अवगाहने धातुः लोट् लकार मध्यमपुरुषः एकवचनं एतान्। सर्वनाम पुल्लिंग एतत् शब्दः द्वितीया विभक्तिः बहुवचनं खगान्। अकारान्तः पुल्लिङ्गः खगशब्दः द्वितीया विभक्तिः बहुवचनम्। एतान् विशेषणं खगान् विशेष्यः। इन पक्षियों को पीड़ित मत करो। भ्राता कथं नु एतेषां पीड़ा भविष्यति। कथम अव्ययः नु अव्ययः एतेषां। सर्वनाम पुल्लिंग एतत् शब्दः षष्ठी विभक्तिः बहुवचनं पीड़ा। आकारान्तः स्त्रीलिङ्गः पीड़ा शब्दः प्रथमा विभक्तिः एकवचनं भविष्यति। भूसत्तायां धातुः लृट् लकार प्रथमपुरुषः एकवचनं। इनको पीड़ा कैसे होगी। भगिनी एतन्नीडम् एतेषां खगानां गृहमेव विद्यते। एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं नीडम्। अकारान्तः नपुंसकलिंग नीडशब्दः प्रथमा विभक्तिः एकवचनं एतेषां। सर्वनाम पुल्लिंग एतत् शब्दः षष्ठी विभक्तिः बहुवचनं खगानाम्। अकारान्तः पुल्लिंगः खगशब्दः षष्ठी विभक्तिः बहुवचनं गृहम्। अकारान्तः नपुंसकलिंग गृहशब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः विद्यते। विदसत्तायां धातुः लट् लकार प्रथमपुरुषः एकवचनम्। एतत् विशेषणं नीडं विशेष्यः। एतेषां विशेषणं खगानां विशेष्यः। यह घोंसला इन पक्षियों का घर ही है। एतानि कपोत्याः अपत्यानि मा स्पृश। एतानि सर्वनाम नपुंसकलिंग एतत् शब्दः द्वितीया विभक्तिः बहुवचनं कपोत्याः। ईकारान्तः स्त्रीलिङ्गः कपोती शब्दः षष्ठी विभक्तिः एकवचनम् अपत्यानि। अकारान्तः नपुंसकलिंग अपत्य शब्दः द्वितीया विभक्तिः बहुवचनं मा अव्ययः स्पृश। स्पृश संस्पर्शने धातुः लोट् लकार मध्यमपुरुषः एकवचनम्। एतानि विशेषणं अपत्यानि विशेष्यः। इन कबूतरी के बच्चों को मत छुओ। कमपि प्राणिनं मा पीडय इति सततं पितृचरणाः अस्मान् उपदिशन्ति। कम सर्वनाम पुल्लिंग किम शब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः प्राणिनं। नकारान्तः पुल्लिंगः प्राणिन् शब्दः द्वितीया विभक्तिः एकवचनं मा अव्ययः पीडय। पीड अवगाहने धातुः लोट् लकार मध्यमपुरुषः एकवचनम् इति अव्ययः सततम्। अव्ययः पितृचरणाः। अकारान्तः पुल्लिंगः पितृचरणशब्दः प्रथमा विभक्तिः
बहुवचनम अस्मान् सर्वनाम अस्मत् शब्दः द्वितीया विभक्तिः बहुवचनम उपदिशन्ति उपपूर्वक दिश अतिसर्जने धातुः लट् लकार प्रथमपुरुषः बहुवचनम। कम विशेषणम प्राणिनम विशेष्यः। किसी भी प्राणी को पीड़ित मत करो, ऐसा हमेशा पिताजी हमें उपदेश करते हैं। अपि नाम विस्मृतं तत्त्वया, अपि अव्ययः नाम नकारान्तः नपुंसकलिंग नामन शब्दः प्रथमा विभक्तिः एकवचनं विस्मृतम् अकारान्तः नपुंसकलिंग विस्मृत शब्दः प्रथमा विभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं त्वया सर्वनाम युष्मत् शब्दः तृतीया विभक्तिः एकवचनं। क्या तुम्हारे द्वारा वह भूला गया? भ्राता दिष्ट्या सम्यक् बोधितः अस्मि अहं भवत्या। दिष्ट्या इकारान्तः स्त्रीलिंगः दिष्टि शब्दः तृतीया विभक्तिः एकवचनं सम्यक् अव्ययः बोधितः अकारान्तः पुल्लिंगः बोधित शब्दः प्रथमा विभक्तिः एकवचनं अस्मि असभुवि धातुः लट् लकार उत्तमपुरुषः एकवचनं अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं भवत्या ईकारान्तः स्त्रीलिंगः भवती शब्दः तृतीया विभक्तिः एकवचनं। सौभाग्य से मैं आपके द्वारा ठीक समझाया गया हूँ। उपकृतः खलु अस्मि उपकृतः अकारान्तः पुल्लिंगः उपकृत शब्दः प्रथमा विभक्तिः एकवचनं खलु अव्ययः अस्मि असभुवि धातुः लट् लकार उत्तमपुरुषः एकवचनं। मैं उपकृत हूँ। इतः परं न कदापि अहं कमपि प्राणिनं पीडयिष्यामि। इतः अव्ययः परम् अव्ययः न अव्ययः कदा अव्ययः अपि अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं कम सर्वनाम पुल्लिंग किम शब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः प्राणिनं नकारान्तः पुल्लिंगः प्राणिन् शब्दः द्वितीया विभक्तिः एकवचनं पीडयिष्यामि पीड अवगाहने धातुः लृट् लकार उत्तमपुरुषः एकवचनं। कम विशेषणम प्राणिनम विशेष्यः। इसके बाद मैं किसी भी प्राणी को पीड़ित नहीं करूँगा। सर्वथा ताताज्याम अनुवर्तिष्यामि सर्वथा अव्ययः ताताज्याम आकारान्तः स्त्रीलिंगः ताताज्या शब्दः द्वितीया विभक्तिः एकवचनम् अनुवर्तिष्यामि अनुपूर्वक ऋतुवर्तने धातुः लृट् लकार उत्तमपुरुषः एकवचनं। तातस्य आज्ञा ताताज्या ताम ताताज्याम। सब प्रकार से पिताजी के आज्ञा का पालन करूँगा। भगिनी एवं एतत् एवं अव्ययः एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम्। ऐसा ही एषः एव सदाचारः एषः सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः सदाचारः अकारान्तः पुल्लिंगः सदाचार शब्दः प्रथमा विभक्तिः एकवचनम्। एषः विशेषणं सदाचारः विशेष्यः। यह ही सदाचार है। एहि वत्स अधुना अस्यां शिलायाम् उपविशावः ईशस्तवनं च कुर्वः। एहि इण्गतौ धातुः लोट् लकार मध्यमपुरुषः एकवचनं वत्स अकारान्तः पुल्लिंगः वत्स शब्दः संबोधन प्रथमा विभक्तिः एकवचनम् अधुना अव्ययः अस्यां सर्वनाम स्त्रीलिंग इदं शब्दः सप्तमी विभक्तिः एकवचनं शिलायाम् आकारान्तः स्त्रीलिंगः शिला शब्दः सप्तमी विभक्तिः एकवचनम् उपविशावः उपपूर्वक विषप्रवेशने धातुः लट् लकार उत्तमपुरुषः द्विवचनम् ईशस्तवनम् अकारान्तः नपुंसकलिंग ईशस्तवन शब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः कुर्वः डुक्रियकरणे धातुः लट् लकार उत्तमपुरुषः द्विवचनम्। अस्यां विशेषणं शिलायां विशेष्यः। ईशस्तवनम् ईशस्य स्तवनम् ईशस्तवनं तत् ईशस्तवनम्। हे वत्स आओ अब इस शिला पर बैठते हैं और ईश्वर की स्तुति करते हैं। इति एकविंशः पाठः।